नयने सरोजहस्ते धवलतरां शुभगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीदनाट्यम् कनककुम्भमुखावसृष्टा स्वग्राहिणी विमलचारुजलमृताङ्गी प्रातर्नमामि जगतां जननीमशेषा लोकादिनाथगृहिणीममृताब्धिपुत्रे कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पादमकृतिं दयायाः बिल्वाटवी मध्यरसरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदां गरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीं कमलासनपाणिनाटे लिखितामक्षरपङ्क्तिमस्य जन्तोः परिमार्जय मातरङ्गीणते धनिकद्वारनिवासदुःखदोग्रीम् अम्बोरुहं जन्मगृहं भवत्याः वक्षस्थलं भर्तृगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम् स्तुवन्ति ये स्तुतिभिरमोभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिकां गुरुतर भाग्यभागिनी